శుక్లాంబరధరం విష్ణు శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ఝాయే సర్వవిఘ్నోపశాంతయే దక్షిణామూర్తి స్తోత్రం నేర్చుకుందాం ఇది పిల్లలందరికీ చదువుకి అన్నింటికి చాలా మంచిది ఇది అందరికీ నేర్పిస్తే శాంతి పాఠ ఓం యో బ్రహ్మాణం విదధాతి పూర్వం యో వై వేదాంశ ప్రహిణోతి తస్మై तं ह देवमात्मा बुद्धिप्रकाशम् मुमुक्षुर्वै शरणमहं प्रपद्ये ध्यानम् ॐ मौनव्याख्या प्रकटिता परब्रह्मतत्त्वं युवानं वर्षिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषन्नं सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीसं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि चित्रं वटतरोर्मूले वृद्धाः शिष्या गुरुर्यवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्नसंशयाः निधये सर्वविद्यानां भिषजे भवरोगिनां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय <coughs> दक्षिणामूर्तये नमः चिद्घनाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति <coughs> मूर्तिद विभागिने देहाय दक्षिणा मूर्त नम अंगुष्टतर्जनेद्र व्याजन योगिना श्रुत्यथ ब्रह्मजीव्य दर्शयनोगता शिव <coughs> ओं शांति शाति शाति विश्वं नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदितं प्रान्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात्तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यस्साक्षात् करणाद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नाना महादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभाच्येतत् तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्ताभ्रुसंवादिनः मायाशक्तिविलासकल्पिता महाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दु सदृशो मायासमाच्छादनात् सन्मात्रः संहरणतो यो भूत् पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्यवस्थास्वपि व्यावृत्तास्वन् वर्तमानमहमिच्छन्तः स्फुरनत्स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस् स्वामी संब संब शिष्याचार्यतया तथा पितृपुत्रेद भे, स्वप्ने जागृति वय पुरुषो माया परिभ्रमितम श्रीगुरमूर्त नम इद्रीदक्षिणाममूर्त भूरंभांस्यन लो निलोम्बरा महर नाधो हिमांसों पुमान इच्छाक्षाति चराचरात्मक मिदम यस्य इवा मूर्त्यस्टकम नान्यत किंचन विद्यते विम्रसताम यस्माद् परस्माद् विभोर

ष्टधा परिणतं चैश्वर्यमव्याहतम् इति श्रीमच्छङ्कराचार्यविरचितं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम् ॐ शान्तिः शान्तिः शान्तिः